देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्नेयत्वं पारयानव्यो अस्मान् षष्टिविरति दुर्गानि विश्वाः उच्च पृथिवी बहुलानपूर्वे भवातो गायतनयाय शन्योः विश्वानि नो दुर्गः जातवेद सिन्धुं न नावादिरितानि वर्षि अग्नेयत्रिवन्मनसा गृणाणो अस्माकं भोजविता तरुणाम् कृतनाचितकं सहमानमुग्रमग्निवं वेम परमास्तदस्तात् सनः परिषदिति दुर्गानि विश्वाक्षामद्देवोऽधिभूतादग्निः रत्नोशिखमेज्यो अध्वरेषु सनाचवोदानव्यच्च सचिस्वां चाग्ने धर्मं विप्रयस्वासुभं च सौभगमयजस्व गोभिर्जुष्टमयोर्षिक्तं तवेन्द्र विष्णोरनुसञ्चरेम नाकस्य पृष्ठमविसंवसानो वैष्णवीह लोकमादयन्ताम् ॐ श्रीकात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात्। ॐ